ओं नमः शिवाय श्रीराजराजेश्वर्याष्टकं दुर्गावर्ग मनोहरां भगवतीं स्वर्गापवर्गप्रदां सन्मार्ग प्रतिबोधिनीं दुरितवर्ग ध्वंसिनीं हंसिनीं तपोमर्गैर्विमृग्यां हृदि ध्यायेत्सं तिसर्गसंहृतिकरीं श्रीराजराजेश्वरीं चण्डीगण्डसुमुण्डमण्डलसा दोर्दण्ड शुण्डायितां मार्ताण्डद्युतिमण्डलप्रतिभट स्वर्णोज्ज्वलत्कुण्डलां दर्पोद्धरण्ड सुरारिकाण्डविचलत् कोदण्डलिमहम् सेवे कण्ड शशाङ्कशेखरावधूं श्रीराजराजेश्वरीम्बुजकोमलारुणमनी आक्षादिपानिप्रभां शुम्भन् बम्बा मधुवल् मधुव्रतालि स्कूरी कालां कृतां श्रीकण्ठप्रियाभामिनीं हृदि भजे श्रीराजराजेश्वरीं श्रीकैलासनिवासिनीं श्रितजानन्दैकसन्दायिनीं व्राजन्मत्तमरालमन्दगमनां मत्तेव कुम्भस्तनीं राके राकेन्दुद्युतिगर्वद्दूर्व मन्दस्मितास्याम् शिवाम् वन्दे कोमलकुन्द कुड्मलधराम् श्रीराजराजेश्वरी यद्ब्रूविभ्रमजुभ्रणाद्भवद्ब्रह्माण्डम् पुरा यत्कारुण्यकटाक्षवीक्षणावशा यत्कारुण्यकटाक्षवीक्षणावशाद्तन्त्यन्तमुल्लासितं यद्ब्रूभङ्गतरङ्गसञ्चलनता निर्दूतमर्देक्षणात् तां वन्दे परमेश्वरार्दाहरिणीं श्रीराजराजेश्वरीं सर्गोध्यानवनान्तरालविहरगन्धर्वकन्यापरां गायन्ती प्रमथाधिनाथररमणीं यां ब्रह्मनादात्मिकां स्वान्तर्वर्तिषडब्जसन्तस्थितवती यां बिन्दुनादात्मिकाम् सम्पश्यन्ति सुयोगिनस्त्विति भजे श्रीराजराजेश्वरीं सेवे हैमवतीं सतीं पशुपते रातन्वतीं सम्पदा मासद्भुरितरङ्गशोषणवतीमानन्दलीलाकृतिं उद्यद्भानुसहस्रादितिहासमालिक्यमौलीद्युतीं मत्तोद्वत्तृणि शुम्भशुम्भधमनीं श्रीराजराजेश्वरीं यत्कारुण्यपरम्परा सुखविभिः मृत्युर्लाब्दरोडिता प्रकृतिभिः शालोश्च निर्धारिता तस्मात्तर्कर्मपदप्रयुक्तविलास तन्मङ्गलेत्यधरा द्वन्द्वे ब्रह्मविलासिनी मनसि तां दुर्गास्तोत्रमिदं पटं भुवि संसारदुर्गातिका सम्पत्सतन्ति कीर्तिसौक्यजयती गायाश्च विद्यान्वितः सद्भक्तिसुखविद्ववाक्पटिमतां मासाद्याद्यदद्भिक्तः सम्प्राप्नोति सुदर्लभान् सुखकरान्नाका नपेन्द्रिप्सितान् अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धत्यं भिक्षां देहीश पार्वती इति श्रीराजराजेश्वर्याष्टकं सम्पूर्णम्